ओम श्री गुरुभ्यो नमः श्रीमद् भगवद्गीता पदमूडव अध्यायं क्षेत्रक्षेत्रज्ञविभागयोगं पदहारव श्लोकमु बहिरन्तश्च भूतानामजरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्ति के ఆయన సమస్త చరాచర భూతముల బయట మరియు లోపల కూడా స్థితమై ఉన్నాడు ఆయన సూక్ష్మమైన వాడు కాబట్టి ఆయనను మనం అర్థం చేసుకోలేము అతి దూరంగాను అత్యంత సమీపముగాను ఉండువాడు ఆ పరమాత్మనే बहिरन्तश्च भूतानां बहिरन्तश्च भूतानाम् अचरम् अचरं चरमेव चरमेव च अचरम् चरमेव च अचरं चरमेव च बहिरन्तश्च भूतानामचरं चरमेव च बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् सूक्ष्मत्वात् तदविज्ञेयम् सूक्ष्मत्वात् तदविज्ञेयम् सूक्ष्मत्वात् तदविज्ञेयम् न्तिके चान्तिके चतत् चतत। दूरस्थं चान्तिके चतत् दूरस्थं चान्तिके चतत् सूक्ष्मत्वात्तविज्ञेयं दूरस्थं चान्तिके चतत् सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थम् चान्तिके च तत् बहिरन्तश्च बहिरन्तश्च भूतानाम् भूतानाम् बहिरन्तश्च भूतानाम् बहिरन्तश्च भूतानाम् अचरम् अचरम् चरमेव च चरमेव च अचरं चरमेव च अचरं चरमेव च बहिरन्तश्च भूतानामचरं चरमेव च बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयम् सूक्ष्मत्वात् तद सूक्ष्मत्वात् तदविज्ञेयं सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं दूरस्थं चान्तिके चान्तिके चतत् चतत् दूरस्थं चान्तिके चतत् दूरस्थं चान्तिके चतत् सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्ति केचतत् सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्ति केचतत् बहिरन्तश्च भूतानाम् बहिरन्तश्च भूतानाम् अचरं चरमेव च अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्ति केच तत् दूरस्थं चान्ति केच तत् बहिरन्तश्च भूतानाम् बहिरन्तश्च भूतानाम् अचरं चरमेव च अचरम् चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थम् चान्तिकेच तत् न्तिकेच तत् बहिरन्तश्च भूतानाम् अचरं चरमेव च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिकेच तत् सूक्ष्मत्वात्तदविज्ञेयम् दूरस्थं चान्तिकेच तत् बहिरन्तश्च भूतानाम् अचरम् चरमेव च बहिरन्तश्च भूतानाम् अचरम् चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्ति केच तत् सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्ति केच तत् बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिकेच तत् बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात्तदविज्ञेयम् दूरस्थं चान्तिके च तत् बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्तिकेच तत् बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात्तदविज्ञेयं दूरस्थं चान्तिकेच तत् बहिरन्तश्च भूतानामचरं चरमेव च बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिकेचतत् सूक्ष्मत्वात् तद् विज्ञेयं दूरस्थं चान्ति केचरन्तश्च भूतानामचरं चरमेव च बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्ति सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्ति केचतत् बहिरन्तश्च भूतानामचरं चरमेव च चा। बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिकेचतत् चा सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्ति केचतत् बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात्तदविज्ञेयं दूरस्थं चान्तिकेच तत् बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिकेच तत्

बहिरन्तश्च भूतानामचरम् चरमेव च सूक्ष्मत्वात्तदविज्ञेयम् दूरस्थम् चान्तिके च तत् बहिरन्तश्च भूतानामचरम् चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थम् चान्तिके च तत् बहिरन्तश्च भूतानामचरम् चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थम् चान्तिके च तत् सर्वम् श्रीकृष्णर्पणमस्तु